स्वागतम्। डीडी न्यूज़ वार्ता प्रसारण समय अथवा प्रधानमंत्री गतरात्रौ सह आवासे विमुद्रीकरण अस्य प्रभावः इति विषये समीक्षा कार्यक्रम अनुष्ठितवान्। उपस्थितेषु वित्त मन्त्रिणां गृह मन्त्रिणां सूचना प्रसार मन्त्रिणां च समर्थ वरिष्ठाः मन्त्रिणः सम्मिलिताः भवन्। वित्त मन्त्रालयं बैंकेषु मुद्रापत्राणाम् उपलब्धता समीक्षा असेसमेंट जनानां समस्या मध्यस्थस्य रोगधनराशि आवरणस्य च सीमा विवर्धिता। सम्प्रति प्रतिसप्ताहं ₹50,000 स्थाने ₹40,000 बैंक लेखाते आगतुं शक्यते। मुद्रापत्रनिवेश सीमा प्रतिसप्ताहं ₹60,000 अस्ति। ATM मुद्रापत्रधनस्य सीमा प्रतिदिनं ₹60,000 समर्थ्य ₹60,000 प्रधानमंत्री अवधि यत् पञ्चशतस्य 1,000 मुद्रापत्राणां विलासलेखप्रचारः आवेदनं च अवरोधिष्यते। निर्णयानां लाभप्राप्तः स्वदक्षत्वं निर्मितो अस्ति। स्वदक्षत्वं सफलीकर्तुं प्रधानमन्त्रिणा बैङ्क् कार्मिकः प्रशंसितः। वार्ता सम्पन्नता सम्पदधर्मा अभिनववार्ताभिश्च सह पुनरागमिष्यामः। भूय तावत् शुभं मङ्गलं च। धन्यवादः।